प्राप्त्यर्थायां प्रीति प्राप्त्यर्थायां आयु आरोग्य प्राप्त्यर्थायां ऐश्वर्य प्राप्त्यर्थायां अप्राप्त लक्ष्मी प्राप्त्यर्थायां प्राप्त लक्ष्मी क्षीरकालः संरक्षणार्थं सर्वमनोकामना परिपूर्णार्थकं श्री भगवती बगलामुखी देवी कृपा आशीर्वाद प्राप्त्यर्थेन यजमान सर्वमनोकामना परिपूर्णार्थकं श्री भगवती बगलामुखी देवी प्रसन्नार्थेन हवन कर्मणा च महामकारेशे। अविघ्नमस्तु। हाथ जोड़िएगा, चार वेदों का ध्यान करना है। ओम ऋग्वेदाय नमः, यजुर्वेदाय नमः,